वेङ्कटरामकृष्णकवयः ये आसन् अवधानरङ्गे मेरुनगसमानधीराः ते अद्य तेषामेव सभा वर्तते। अपि च तैः सम्बद्धं स्थलमिदं तिरुपतिवेङ्कटकविभ्यः अपि अत्र बहु सम्बन्धं वर्तते। तेभ्यः नमस्कारान् समर्पितुम् इच्छया उत्पन्नमालां समर्पयामि। निजप्रपञ्चे नाम निजजीवनेषु ते साहितीसमरे परस्परं वैरेण साहित्यवैरेण आसन्, किन्तु इदानीम् एकस्मिन् पद्येन एव नमस्कारं समर्पयामि सम्प्रार्थयामि यत् सामरस्येन मम आशीर्वचनं कुर्वन्तु। सन्तत साहिती समरलग्नवधान विधान कारणान् भारतगीरतादि बहुरम्य सुकाव्यनगप्रदायकान्। काव्यानां पर्वतमेव तैः अस्मभ्यं दत्तं। काव्यनगप्रदायकान् आन्ध्र सरस्वती वदन पंकजजातल सत्सु वाङ्मयान् वदन पंकजजातल सत्सु वाङ्मयान्। वेङ्कटरामकृष्णवर तिरुपति वेङ्कट सत्कवीन् भजे। वेङ्कटरामकृष्णवर तिरुपति वेङ्कट सत्कवीन् भजे।